ॐ श्री परमात्मने नमः। अथ एकविंशोऽध्यायः। अथातोष्टो निन्दितीयम् अध्यायं व्याख्यास्यामः। इति अस्माह भगवान् आत्रेयः। इह खलु शरीरम् अधिकृत्य अष्टौ पुरुषा निन्दिता भवन्ति। तद्यथा अतिदीर्घश्च, अतिरस्वश्च, अतिलोमा च, अलोमा च, अतिकृष्णश्च, अतिगौरश्च, अतिस्थूलश्च, अतिक्रूशश्चेति। तत्र अतिस्थूल कृशयोः भूय एव अपरे निन्दितवेषा भवन्ति। अतिस्थूलस्य तावत् आयुषः रासः जवोपरोधः क्रच्छ्रव्यवायता दौर्बल्यं दौर्गन्ध्यं स्वेदाबाधः क्षुत् अतिमात्रं पिपासातियोगश्चेति भवन्ति अष्टौ दोषाः। तत् अतिस्थूल्यम् अतिसम्पूरणात् गुरु मधुर शीत स्निग्धोपयोगात् अव्यायामात् अव्यवायात् दिवास्वप्नात् हर्ष नित्यत्वात् अचिन्तनात् बीज स्वभावात् चोपजायते। तस्य हि अतिमात्रमेदस्विनो मेद एवोपचीयते न तथेतरे धातवः। तस्मात् अस्यायुषो ह्रासः शैथिल्यात् सौकुमार्यात् गुरुत्वाच्च मेदसो जवोपरोधः। शुक्रा बहुत्वान् मेदसा व्रतमार्गत्वाच्च क्रच्छ्र व्यवायता दुर्बल्यम् असमत्वात् धातूनां दुर्गन्ध्यं मेदो दोषान् मेदसः स्वभावात् स्वेदनत्वाच्च। मेदसः श्लेष्मसंसर्गात् विष्यन्दित्वात् बहुत्वात् गुरुत्वात् व्यायामासहत्वाच्च स्वेदाबाधः तीक्ष्णाग्नित्वात् प्रभूतकोष्ठवायुत्वाच्च क्षुत् अतिमात्रं पिपासातियोगश्चेति। भवन्ति चात्र मेदसाव्रतमार्गत्वात् वायुः कोष्ठे विशेषतः चरन् सन्दुक्षयत्यग्निम् आहारं शोषयत्यपि तस्मात् स शीघ्रं जरयत्याहारं चातिकाङ्क्षति। विकारांश्चास्नुते घोरान् काश्चित् कालव्यतिक्रमात् एतावुपद्रवकरो विशेषात् अग्निमारुतो एतौ हि दहतः स्थूलं वनदावो वनं यथा मेदस्यतीव संवृद्धे सहसैवानिलादयः विकारान् दारुणान् कृत्वा नाशयन्त्याशु जीवितम्। मेदो मांसातिवृद्धत्वात् चलस्फिगुदरस्तनः अयथोपचयोत्साहो नरोते स्थूल उच्यते इति मेदस्विनो दोषा एतवो रूपमेव च निर्दिष्टं वक्ष्यते वाच्यम् अतिकार्ष्ये त्वतः परम् सेवारुक्षान्नपानानां लङ्घनं प्रमितासनं क्रियाति योगः शोकश्च वेगनिद्राविनिग्रहः रूक्षस्योद्वर्तनं स्नानस्याभ्यास प्रकृतिर्जरा विकारानुशयः क्रोधः कुर्वन्त्यतिकृशं नरम्। व्यायाममतिसौहित्यं क्षुत्
पिपासामयौषधम् कृशो न सहते तद्वत् अतिशीतोष्णमैथुनम् प्लीहाकाशक्षयः श्वासो गुल्मोर्षां स्यूदराणि च कृशं प्रायोभिधावन्ति रोगाश्च ग्रहणीगता शुष्कस्पिक् उदरग्रीवो धमनीजालसन्ततः त्वगस्थिशेषोऽतिकृशः स्थूलपर्वाणरो मतः सततं व्याधितावेता वते स्थूलकृशो नरो सततं चोपचर्यो हि कर्षणैर्ब्रह्मणैरपि स्थूल्यकार्ष्येवरं कार्ष्यं समोपकरणौ हितौ यद्युभो व्याधिरागच्छेत् स्थूलम् एवातिपीडयेत् सममांस प्रमाणस्तु समसंहननो नरः दृढेन्द्रियो विकाराणां न बलेनाभिभूयते क्षुत्पिपासा तपसः शीतव्यायामसंसहः समपक्ता समजरः सममांस च यो मतः गुरुचातर्पणं चेष्टं स्थूलानां कर्षणं प्रति कृशानां ब्रह्मणार्थं च लघुसन्तर्पणं च यत् वातघ्नान्यन्नपानानि श्लेष्ममेदोहराणि च रूक्षोष्णाबस्तयस्तीक्ष्णा रूक्षाण्युद्वर्तनानि च गुडूची भद्रमुष्टानां प्रयोगस्त्रैफलस्तथा तक्रारिष्टप्रयोगश्च प्रयोगो माक्षिकस्य च विडङ्गं नागरं क्षारः काललोहरजो मधु यवामलकचूर्णं च प्रयोगः श्रेष्ठ उच्यते बिल्वादिपञ्चमूलस्य प्रयोगः क्षौद्रसंयुतः शिलाजतु प्रयोगश्च साग्निमन्थरसः परः प्रशातिका प्रियङ्गुश्च श्यामाकायवकाय वा जूर्णाव्वा कोद्रवा मुद्गा कुलत्थाश्चक्रमुद्गकाः आढकीनां च बीजानि पटोलामलकैः सह भोजनार्थं प्रयोज्यानि पानं चानुमदूदकम् अरिष्टांश्चानुपानार्थे मेदो मांसकफापहान् अतिस्थूल्यविनाशाय संविभज्य प्रयोजयेत् प्रजागरं व्यवायं च व्यायामं चिन्तनानि च स्थूल्यमिच्छन् परित्यक्तुं क्रमेणाभिप्रवर्धयेत् स्वप्नो हर्षः सुखाशय्या मनसो निर्भृतिः क्षमः चिन्ताव्यवाय व्यायाम विरामः प्रियदर्शनम् नवान्नानि नवं मद्यं ग्राम्यानुपौदकारसा संस्कृतानि च मांसानि दधिः सर्पी पयांसि च इक्षवः सालयो माषा गोधूमा गुडवैकृतं बस्तयः स्निग्धमधुरास्तैलाभ्यङ्गश्च सर्वदा स्निग्धम् उद्वर्तनं स्नानं गन्धमाल्यनिषेवणम् शुक्लं वासो यथा कालं दोषाणाम् अवसेचनं रसायनानां वृष्याणां योगानाम् उपसेवनं
हत्वाति कार्ष्यम आदत्ते द्रोणाम उपचयम परम अचिंतनच्च कार्याणं ध्रुवं संतर्पणेन च स्वप्न प्रसंगाच्च नरो वराह इव पुष्यति यदा तु मनसि क्लान्ते कर्मात्मानः क्लमान्विताः विषयेभ्यो निवर्तन्ते तदा स्वपिति मानवः निद्रायत्तं सुखं दुःखं पुष्टिः कार्ष्यं बलाबलं व्रशता क्लीबता ज्ञानम् अज्ञानं जीवितं न च अकालेति प्रसंगाच्च न च निद्रा निषेविता सुखायुषी परा कुर्यात् कालरात्रिरिवापरा सैव युक्ता पुनर्युङ्क्ते निद्रा देहं सुखायुषा पुरुषं योगिनं सिद्ध्या सत्या बुद्धिरिवागता गीताध्ययनमद्य स्त्री कर्मभाराद्वकर्षिताः अजीर्णिनः क्षतः क्षीणा वृद्धा बालास्तथा बलाः तृष्णातिसारसूलार्ता स्वासिनो हि किनः कृशा पतिताभिहतोन्मत्ता क्लान्ता या न प्रजागरै क्रोधशोकभयक्लान्ता दिवा स्वप्नोचिताश्च ये सर्व एते दिवा स्वप्नं सेवेरन् सार्वकालिकं धातुसाम्यं तथा येषां बलं चाप्युपजायते श्लेष्मा पुष्णाति चांगानि स्थैर्यं भवति चायुषः ग्रीष्मे त्वादानरूक्षाणां वर्धमाने च मारुते रात्रीणां चाति संक्षेपात् दिवा स्वप्नः प्रशस्यते ग्रीष्मवर्जेषु कालेषु दिवा स्वप्नात् प्रकूप्यतः श्लेष्मपित्ते दिवा स्वप्नस्तस्मात् तेषु न सस्यते मेदस्विनः स्नेहनित्या श्लेष्मलाश्लेष्मरोगिणः दूषीविषार्ताश्च दिवा न शरीरं कदाचन हलीमकः शिरः शूलं सेमित्यं गुरुगात्रता अङ्गमर्दोऽग्निनाशश्च प्रलेपो हृदयस्य च शोफारोचकरल्लास पीन सार्धावभेदका कोठारुपिडका कण्डूस्तन्द्रा कासोगलामया स्मृतिबुद्धिप्रमोहश्च संरोधः स्रोतसां ज्वरः इन्द्रियाणाम् असामर्थ्यं विषवेगप्रवर्तनं भवेन्द्रेणां दिवा स्वप्नस् स्याहि तस्य निषेवणात् तस्माद्हिताहितं स्वप्नं बुद्ध्वा स्वप्यात् सुखं बुधः रात्रौ जागरणं रुक्षं स्निग्धं प्रस्वपनं दिवा अरुक्षमनभिष्यन्दि त्वासीन प्रचलायितं देहवृत्तौ यथा हारस्तथा स्वप्नः सुखो मतः स्वप्नाहारसमुत्थे च स्थूल्यकार्ष्ये विशेषतः अभ्यङ्गोत्सादनं स्नानं ग्राम्यानुपौदकारसाः शाल्यन्नं सदधि क्षीरं
स्नेहो मद्यं मनः सुखं मनसोऽनुगुणागन्धा शब्दाः संवाहनानि च चक्षुषोस्तर्पणं लेपः शिरसो वदनस्य च स्वास्तीर्णं शयनं वेश्म सुखं कालस्तथोचितः आनयन्त्यचिरान् निद्रां प्रनष्टाया निमित्ततः कायस्य शिरसश्चैव विरेकच्छर्दनं भयं चिन्ता क्रोधस्तथा धूमो व्यायामो रक्तमोक्षणम् उपवासो सुखाशय्या सत्त्वोदार्यं तमोजयः निद्राप्रसङ्गमहितं वारयन्ति समुत्थितम् एत एव च विज्ञेया निद्रानाशस्य हेतवः कार्यं कालो विकारश्च प्रकृतिर्वायुरेव च तमो भवाश्लेष्मसमुद्भवाच मनः शरीरश्रमसम्भवाच आगन्तुकी व्याध्यनुवर्तिनी च रात्री स्वभाव प्रभवाच निद्रा रात्री स्वभाव प्रभवामताया ताम्भूतधात्रीं प्रवदन्ति तज्ज्ञा तमो भवामाहुरघस्य मूलं शेषा पुनर्व्याधिषु निर्दिशन्ति तत्र श्लोकाः निन्दिता पुरुषास्तेषां यो विशेषेण निन्दितो निन्दिते कारणं दोषास्तयोर्निन्दितभेषजम् एभ्यो यदाहिता निद्रा एभ्यश्चाप्यहिता यदा अतिनिद्राया निद्राय भेषजं यद्भवाच सा या यथा प्रभावाच निद्रा तत्सर्वमत्रिजः अष्टौ निन्दितसङ्ख्याते व्याजहार पुनर्वसुः इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने अष्टौ निन्दितीयो नाम एकविंशतितमोऽध्यायः इति श्रीधन्वन्तरिरर्पणमस्तु।